गुरुभ्यो नमः। हरिः ओम्। अथ श्रीमन्नारायणीयम् षड्विंशतितमं दशकम् गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमाधित्यकामम् कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शत्वाथैनं प्रत्यघात्सोऽपि लेभे हस्तेन्द्रत्वं त्वत्स्मृतिर्व्यक्तिधन्यम् दुग्धाम्भोधेर्मध्यभाजि त्रिकूटे क्रीडन् शैले योतपोयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभग स्वेन स्तेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मदान्तः सरस्यां यूथैः साधन्पत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापान् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानां त्वत्सेवाया वैभवादुर्निरोधं युध्यन्तन्तौ वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाग्रसिद्ध्यै नक्राक्रान्तं हस्तिवर्यौ व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्माननिष्टं स्तोत्रं श्रेष्ठं सोन्वगादित्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैनागमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् साक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं गतस्त्वं दिष्णौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरमणिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते सशापशक्रं काक्षान्तिस्त्वदितरदेवतांशजानां शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाध्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्यै सुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिचकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैः सुरौघे
मन्थानन्नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिवरत्राम् पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजत्वं भुजगमुखे करोऽसुरारीन् शुद्धाद्रौ शुभितजलोदरे तदानीं दुग्धाधौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुं कठोरपृष्ठां वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोधे कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेतुर्दृढमिह सम्मतेन सर्वे आविश्यद्विदयगणेऽपि सत्पराजे वैवश्यं परिशमयन्नविवृधस्तान् उद्दामभ्रमनजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदा उद्भ्रान्तानुनुमुरुपादपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव विस्तृतशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्राम्यद्भगुतिमिनक्रचक्रवाले तत्राधौ चिरमथितेऽपि निर्विकारे एकस्त्वं खरयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि लोकान् इति श्रीमन्नारायणीये क्षीराब्धिमतने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मीस्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनम् च करलन्तरलानलं पुरस्तात् जलधेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तामृषिशून्यता श्रीदामन् हयरत्नमभूदधेभ्य रत्नम् द्युतरुश्चाप्सरसः तानि जगदीश भवत्परा ददानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहया बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकाव्यतारेत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुक्तत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्ताममरादयोन्वभूषन् वरनसृजमातभृङ्गनाथां ददती सा कुचकुम्भमग्धयाना पदसिञ्चितमञ्जुनोपुरात्वां कलितौ व्रीलविलासमाससाद गिरिशदृघिनादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसातरसाममानिथैनां भुवनानां जननीमनन्यभावां
पदुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमाददानी खलु वारुणी निरागात् तमसः पदवीमदा स्वमेनामतिसम्माननया महासुरेभ्यः करुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्यामखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटात्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकोनत्रिंशत्तमं दशकम् देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं भरत्सूदैतेषु दानशरण ननु नीयदेवान् सद्यस्थिरोधति तदेव भवत्प्रभावात् उद्यत्स्वयूथ्यकलहादितिजा बभूवुः श्यामां तुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे कृष्णाकुलाः प्रतिययुत्स्वदुरोजकुम्भे हात्वां मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशा नभियाचतो मोन् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदासुधा कलशमेषु ददत्सु सात्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेव दैत्याः लीलाविलासगतिभिः समदासुधान्ताम् अस्मास्वियन् प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्व समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधौ व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु तत्त्वागते त्वयि सुरैः खलु ते व्यगृह्णन् घोरे तमूर्च्छतिरने बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वङ्कालनेमिमथमालिमुखाञ्जघ्नः शक्रो जघानबलिजम्भवलान् सपाकान् शुष्कार्धदुष्करवधेनमुचौ फेनेन नारदगिरान्यरुणोरनन्त्वं योषावपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदभिमतं त्वमथोतिरोधाः आरामसीमनि च कन्दुकघातलीलालोलायमाननयना कमनीमनोज्ञां त्वामेष वीक्ष विगलत्वसनामनो भूवेगादनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि विधृतवती मुखदाव्य देवः वीर्यप्रमोक्षविकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ इति श्रीमन्नारायणीये देवानामृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते
नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रिंशत्तमं दशकं वामनावतारवर्णनम्। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णा टङ्काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनं ददुदितं किप्पयोव्रताख्यं साद्वादशाहमचरत्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यम् अदीक्षणमिते प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधदत्तदानी प्राप्तोऽसि गर्भमतिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपम् साद्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्याम् त्वन्तक्षणे पटुतमौ वटुरूपमाधाग तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्षवलयाधिभिरच्यमानः ते दीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचितगौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरनाथमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आसेधुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्य रूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनित्यपादौ दत्तो यमन्वधृतमो धनितीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोन् तदितन्दिति चोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सत्त्वौ विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकत्रिंशत्तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितौ विप्रसूनो वद त्वम् वित्तं भक्तं भवनमवनीवापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं
सर्वं देहि तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह कियाचसे बालिशस्त्वं सर्वां भूमिर्विमुखिममुने व्यालपत्वां सदृप्यन् यस्मादर्पा त्रिपदपरिपूत्यक्षमः क्षेपवादान् बन्धं चासावगमददर्भोऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैनापि तुष्येत्युक्तेऽस्मिन् वरद भवते पातु कामेथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणातम् मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्यानि च दयितया दत्तपाद्याय तुभ्यम् चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वम् निस्सन्देहन्दिति कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरिषय सामरा पुष्पवर्षम् दिव्यं रूपं तव च ददितं पश्यता विश्वभाजाम् उच्चैरुच्चैरवृदधवदीकृत्य विश्वाण्डभाण्डम् तत्पादाङ्ग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि च पुनः यञ्जलौ विश्वलोकान् हर्षोत्कर्षासुभगुननुते खेचरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचर जाम्बवान् भक्तिशाली तावद्दैत्यास्तनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरा तीर्थपातालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादीः कार्तीयीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वाम् दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽस्मि पुण्यैः लोकस्ते स्तुत्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरीत्यन्वगृह्णान् बलिन्तम् विप्रैः सन्तानितमखबर पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तो यदकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्स किल मत्स्यरूपम् सत्यौ वृतस्य द्रुमिलाधिभर्तुः नदीजले तत्पयतस्तदानीम् हराञ्जलौ सञ्ज्वलिताकृतित्वम् अदृश्यथा कश्चन बालमीनः क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्ये मुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कोपं वापीं सरश्चानशिषे विभो त्वम् योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पधिदृक्षुमेणं सप्ताहमास्वेदि वदन्नयासीः
प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन्युद्घूर्णमानश्चरणय्ययौ त्वाम् धरान् पदादेशकरीमवाप्ताम् नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु तचेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृतियोजनलक्षदीर्घां दधानमुच्चैतरदेजसन्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुत्या त्वतुङ्गशृङ्गे तरणिम्बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानोऽनुवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यवृतभूमिपन्तं वैवस्वताख्यम् अनुमादधानः क्रोधाधयग्रीवमभिद्धृतो भूः स्वथुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रवञ्चनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।